नीचे रवे परिचराराया नम बदये नमो नमो वंचदे परिवंचदे सायो नम बदये नमो नमो निखंगेड़ाई पुदिमते तस्करा नम बदये नमो नमः श्रीकाई दिवोज दागम हिद्यो मुश्कदाम बदये नमो नमः श्रीमद्योन कंचर व्योग्रंदा नम बदये नमः नमो श्री केली निचराय कुलुंचा नम बदये नमो नमः एकुमद्भोधन वाय विचवो नमो नमः या तन्वाने भ्यः पदग्रहाने विचवो नमो नमः आयुष दिवसम विचवो नमो नमः वेश्रेज दिवो विद्युत विचवो नमो नमः सपद्यो जागर विचवो नमो नमः सयाने भ्यः आसीने विचवो नमो नमः इष्टद्यो धावत विचवो नमो नमः सभाभ्यः सभापति विचवो नमो नमः स्वेभ्यो सपति विचवो नमो नमः आव्याजनेभ्यो विधीयन्ते विचवो नमो नमः गणाधिपते विचवो नमो नमः गणेभ्यो गणपति विचवो नमो नमः दातेभ्यो व्रातपति विचवो नमो नमः कृतेभ्यो कृतपति विचवो नमो नमः विरूपेभ्यो विश्वरूपे विचवो नमो नमः सेनाभ्यः सेनानि विचवो नमो नमो रथेभ्यो रथे विचवो नमो नमः क्षत्रियः संग्रहेत्रे विचवो नमो नमो महाभ्यो अर्वके विचवो नमः नमः तक्षभ्यो रथकारे विचवो नमो नमः कुलालेभ्यः कर्माले विचवो नमो नमः निखादिभ्यः पञ्जिष्ठे विचवो नमो नमः स्वनिभ्यो मृगेभ्यो विचवो नमो नमः स्वभ्यः शुपति विचवो नमो नमः भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमः नीलग्रीवाय च सिद्धिगन्धाय च नमः कपर्दिने च वृत्तकेशाय च नमः सहस्राक्षाय च सुरधनमने च नमः गिरिशयाय च सिद्धिविष्ठाय च नमः मेधिष्ठमाय च कुमते च नमः हृष्वाय च वामनाय च नमः बृहते च बर्हीयसे च नमः वृद्धाय च सप्रदे च नमः व्याय च प्रथमाय च नमः यासमे च अजिराय च नमः सिद्ध्याय च सिद्ध्याय च नमः वर्म्याय च वसन्याय च नमो नादेयाय च वेद्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धिन्याय च नमः सौभ्याय च पृथुतर्याय च नमः याम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमः अर्वजाय च फल्याय च नमः वर्ण्याय चक्षाय च नमः श्रवाय च पृथुतर्वाय च नमः यासुकीर्णाय च सुरथाय च नमः शूराय च वभेदिने च नमः बिल्मिने च कवचिने च नमः वर्मिणे च पर्वतिने च नमः श्रुताय च श्रुतसेनाय च नमः द्वन्द्वभ्याय च हनन्याय च नमः धृष्टवे च विमिषाय च नमो निखण्डिरे च भुजमते नमः तीक्ष्णे खगे चायुधिने च नमः स्वायुधाय च शोधनमने च नमः श्रुतियाय च पथियाय च नमः कात्याय च नित्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कौत्याय च वध्याय च नमः विद्याय च तप्याय च नमः मेध्याय च विरुद्याय च नमः वार्ख्याय च नमः भाग्याय च रश्म्याय च नमः वास्तव्याय च वास्तपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः संगमे च पशुपतये च नमः उग्राय च भीमाय च नमः अग्निवधाय च दूरेवधाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः सम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमः पाद्याय च वाजाय च नमः पुत्रणाय च उत्तरणाय नमः तृतीयाय च कुल्याय च नमः सस्याय च अरण्याय च नमः शिपत्याय च प्रभाजाय च नमः किवंशिराय च क्षराय च नमः कपर्दिने च पुलस्तये च नमः इरड्याय च प्रपद्याय च नमः वज्राय च गोष्ठाय च नमः तलव्याय च